स्तः दानो हिन्वन्पध्वरम् अपो देवीरुपह्वये यत्र गावः पिबन्ति नः इन्दुभ्यः कर्त्वम् भविः अप्वा अन्तरमृतमप्सुभेषजमपामुतः प्रशस्तये तेधा भवदवाजिनाः अप्सुभे सोमो अब्रवीदन्तर्विश्वानि भेषजा अग्निम् च विश्वसम्भुवमापश्च विश्वभेषजीः आपः प्रणीतभेषजम् वरोदम् तन्वे एवम योऽग्रसूर्यम् गृहे यावप्रवहत यत्किञ्च दुरितम् मयि यद्वाहमभिरुद्रोह यद्वा सेवमुतानृतम् आपो अद्यान्वचारिषम् रसेन समगस्महि पयस्वानग्नागहितम् मासम् दृजवर्चसा वर्चसा दृजसम् प्रजया समायुषा विद्युर्मे अस्य देवा इन्द्रो विद्यात् सहर्षिभिः तस्य नूनम् कथमस्यामृतानाम् मनामहे चारुदेवस्य नाम मह्यादितये पुनस्तात् पितरम् च दृशेयम् मातरम् च अग्नेर्वयम् प्रथमस्यामृतानाम् मनामहे चारुदेवस्य नाम मह्यादितये पुनस्तात् पितरम् च दृशेयम् मातरम् च अभित्वा देवसवितरीशानम् वार्याणाम् तदा बन्धागमीमहे यश्चिद्धिता युद्धा भगस्तमानः पुराणिगः अग्नेनो हस्तयोर्दधे भगभक्तस्य ते वयमुदासे मतवावसा ऊर्ध्वानम् राय आरभे महिते क्षत्रन्नदहो न मन्यम् वयस्तनामी पतयन्त आपोः देवापो अनिविषम् चरन्तीर्न एवातस्य प्रमिनन्त्यध्वम् बुद्धे राजा वरुणो मनस्योध्वम् स्तूपम् ददते भूतदक्षः नीलीयास्तुरुपरि बुद्धयेनामस्मे अन्तर्निहिताः केतवस्योः पुरम् विराजा वरुणस्य कारसूर्याय पन्थामन्वे तवावो अवदेवादा प्रतिघातमे करुतापत्ता हृदया विधश्चिते तदन्ते राजन् भिषजः सहस्रमूर्तिगभीरासो मजिष्टे अस्तु बाहस्वदूरे निर्दिम्बराजैः कृतम् जिनेन प्रमोमुद्यस्मत् अमीयरिक्षानिहीदासभुच्चानक्तन्तृष्वे गुहादिद्धिवेयोः अदब्धानि वरुणस्य व्रतानि विजागसश्चन्द्रमानक्तमेति तत्पायामि ब्रह्मणा वन्दमानस्तदास्ते यजमानो हविर्भिः अहेलमानो वरुणेन बोध्युरोधम् समानाय प्रमोषीः तदेन्नक्तम् दद्दिव
वामह्यमाहस्तदयम् केतो हृद आविचष्टे पुनस्ते भोयमस्मद्गृहीतस्तो अस्मान् राजा वरुणो मुमोक्तो पुनस्ते भोयस्मद्गृहीतस्पृष्ट्वादित्यम् द्रुपदेषु बद्धः अवैयम् राजा वरुणस्सृज्यात् विद्वाङ्गलब्धो विमुमोक्तुपासाने अवादेहेलो वरुणनमोऽभिनवयज्ञेभिरीमहे हविर्भिः स्वयन्नस्मभ्यमसुरप्रदेताराजन्येनाम् दिशिस्वतः कृतानि उदस्तमम् वारुणपाशमस्मदमाधमम् विमध्यमाम् श्रथाय तथा वयमादित्यव्रतेतवानागसो अधीतये स्याम यश्चिद्धिते दिशो यथा प्रदेव वरुणव्रतम् नीवसेद्य विद्यवि मानावधाय हत्नवे लीलालस्य रीरदः माह्रीणानस्य मन्यवे विव्रीलीकाय ते मनोरथीरश्वन्दसन्दीतम् येर्भिर्वारुणसीमहि पराहि मे विमन्यमः पदम् दिवस्य इष्टये वयो नवसतीरुप क्षत्रश्रियन्नरमावरुणम् कलामहे लीलायो निचक्षसम् प्रयुत्समानमासा देवेनम् प्राणप्रयुच्छतः धृतव्रताय दासुषे वेदायो वीराम् पदमन्तरिक्षेण पतताम् वेदनामः समुद्रियाः वेदमासो धृतव्रतोद्वादतः प्रजापतः वेदायवुपजायते वेदवादस्य वर्तनि मुरोरिष्वस्य बृहतः वेदाये अध्यासते निषदादधृतव्रतो वरुणः पस्या आस्मात् राज्याय सुक्रतुः अधो विश्वान्यद्भूतादिगित्वाम् अभिपश्यति जगत्वा विश्वाः सुक्रतुरादित्यः सुपथाकरत् प्रणआयुंशितारिषत् बिभ्रद्राविम् हिरण्ययम् वरुणो मस्तनिर्निजम् परिस्पशो निषेदिने अयम् दिक्सम् दिक्सवो न दृह्वा नो जनानाम् तदेवमभिमादयः तयो मानुषेष्वायसश्चक्रे असाम्या अस्माकमुदरेष्वा परामेयम् जिभीतयोगाभो न गम्योतीरनो इच्छन्तीलुरुचक्षसम् तन्ववाचामहे पुनर्यतो मे मध्वाभृतम् भूते रक्षदसे प्रियम् दर्शम् विश्वदर्शकम् दर्शम् रथमधिक्षमि एतायुषतमे गिराः इमम् मे वरुणश्रुधीहवमृत्या च मृणय वाममस्युराचाके त्वम् विश्वस्य मेधिरजिवश्चग्मश्च राजसि प्रजामाणि प्रतिश्रुधि
उदुत्तमम् बुद्धिनो विपासम् मध्यमम् श्रीत अपाधमानि जीवसे प्रतिष्ठाहि मीये द्यवस्त्राण्योर्जाम् पते श्रीमन्नो अध्वरम् यजा निरोः तामलेऽन्यस्तदाय विष्टमन्माभिः अग्ने दिवित्मदामचाः आयुष्मा सूनवे दिताभिर्यजत्यापये तथा सख्ये वरेण्यः आनो बर्हि विषादसो वरुणो मित्रो अर्यमा ईदम् सुमनोषो यथा ऊर्यहोदरस्य नो मन्दस्व सख्यस्य च इमा पुरुश्रुधीगिराः यच्छिद्दिशस्वधातना देवम् देवञ्जिजामहे ये युद्धूयते हविः ऋजोनो अस्तु विस्पतिर्होता मन्त्रो वरेण्यः स्वग्नयो भयम् स्वग्नयो हि वार्यम् देवासो दधिरे जनः स्वग्नयो मनामहे अथा न उभये राममृगमत्यानाम् सहस्रम् दुःप्रशस्तयः विस्मेभिरग्ने अग्निभिरिमम् यज्ञमिदम् वदाः तनोधाः सहसोऽयः अस्वन्नत्वा वारमन्तम् वन्दद्या अग्निम् नमोभिः सम्राजम् तमध्वराणाम् प्रधानस्तोमस्तवसावसुप्रागामासु देवाः ये त्वाम् अस्माकम् बभूयात् दूराश्चासात्तनिमत्यादघायोः वाहिदविद्विस्वायोः इममूढत्वमस्माकम् सलिङ्गायत्रम् नव्यांसम् अग्ने देवेषु प्रबोधः आनो भज परमेष्वावाजेषु मध्यमेषु त्रिक्षामस्वो अन्तमस्य भक्तासि चित्रभानो सिन्धोरोर्मावुपाकः तद्योदाशुषे क्षरसि यमग्ने वृत्समर्त्यमभावाजेषु यञ्जुनाः स्वयं काचस्वतीरिषाः अकीरस्य दहन्त्यवर्येताकयस्यचित् वायो अस्ति श्रवाय्याः तवाजम् विश्वचर्षनिरर्मद्भिरस्तु स्वरूपा विप्रेभिरस्तु सनीता तदामोधतद्भिविद्धिविषेवीषे यज्ञियाय सोमम् रुद्रायशीकम् मानो धूमकेतुः पुरुश्चन्द्रः देवाजायिन्वतु परेवाङ्गीव विश्वदर्देव्यः केतुश्रेणो नः उक्तैरग्निर्बृहद्भानुः नमो महद्भ्यो नमो अद्भगेभ्यो नमो युवद्भ्यो नम आसिनेभ्यः यजामदेवान्यदि शक्नवामहात्याय स्वस्तम् समाविक्षिदेवाः यत्र ग्रावा पृथुभद्रभूर्ध्वो भवति सोतवे पुरोखलसुता नाम वेद्यम्
प्रजल्गुलः तद्भावेव जघनाधिकमन्याधृता लोकालसुता नाम वेद्यम् प्रजल्गुलः यत्र नार्यवच्चवमोपच्चवम् च शिक्षते लोकालसुता नाम वेद्यम् प्रजल्गुलः यत्र मन्थाम् विभद्रते रश्मीयणीतमायीव लोकालसुता नाम वेद्यम् प्रजल्गुलः यच्चिद्धित्वम् गृहे गृहवलोकलकयुज्यसे इह द्युमत्तामम् वदयदामिवदुन्दुभिः तस्माते वनस्पते वातो विभात्यक्रमित् अतो इन्द्राय पातामे सुमसोमामुलूखल आयजीवाय साता माता ह्यो पुत्रावीजभृतः हरीयिवान्ताम् जिवत्सदा आनो अद्यवनस्पतिर्ष्वा वृष्णेभिः स्तोतृभिः इन्द्राय मधुमत्सुतम् स्वच्छष्टम् दम्बोद्भरसोमम् पवित्रासृज विधेहि कोरधिपति यच्चिद्धि सत्यसोमपानासस्तायि भस्मसि आसून इन्द्रम् दयगोष्ठस्तेषु सुभिरुदहस्तेषु तुवीमघ क्षिप्रिन्वाजानाम् पते सती वस्तव दंसना आसून इन्द्रम् दयगोष्ठस्तेषु सुभिरुदहस्तेषु तुवीमघ विश्वामयामि सोदृशा सस्ताममुद्यमाने आसून इन्द्रसंदयगोष्ठस्तेषु सुभिरुदहस्तेषु तुवीमघ असम्भुत्यारातयो बोधन् शूररातयाः आसून इन्द्रसंदयगोष्ठस्तेषु सुभिरुदहस्तेषु तुवीमघ तमिन्द्रगर्भम् वेणनुबन्तम् पापयामुया आसून इन्द्रसंदयगोष्ठस्तेषु सुभिरुदहस्तेषु तुवीमघ अतादिकुम्भृणाच्च दूरम् वातो वनादधि आसून इन्द्रसंदयगोष्ठस्तेषु सुभिरुदहस्तेषु तुवीमघ सर्वम् परिक्रोशम् जहि जम्भया कृतदाश्वम् आसून इन्द्रसंदयगोष्ठस्तेषु सुभिरुदहस्तेषु तुवीमघ वादयन्त्रम् कृमिम् यथा वादयन्तः सदक्रतुम् संनिष्ठम् सिञ्चयन्तुभिः वायस्विनीनाम् सहस्रम् वासमाशिरा येषो निम्नम् नरीयते संयन्वदाय सृष्टिना येनाह्यस्योदरे रुद्रोणव्यजो दधे अयमूते समादसि कपोता इव गर्भधिम् वदस्तश्चिन्नवोहसे गोत्रम् राधानाम् पदे गिर्वाहो वीरजस्य ते विभूतिरस्तु भूमृता गोत्रस्तिष्ठानभूतयेऽस्मिन्वाजे सुरक्षरो समन्येषु प्रवामहै योगे योगे नमस्तरम् वाजे वाजे हवामहे प्रकाराय इन्द्रमूहये
मध्यनिस्रवत्सहस्रिणीभिरूतिभिः वाजेभिरुपानोहवम् अनप्रत्नस्यौकासो हुवेतु विप्रचिन्दरम् यन्ते पूर्वम् पिता हुवे वयम् विष्णवारासात्महे पुरुहूता सखेमसोजऋतृभ्याः अस्माकम् शुक्रणीनाम् सोमपास्त्वमपाम्ना सखेमध्यम् स्वधीनाम् तथा तदस्तु सोमपास्तखेमध्यम् तथा कृणौ यथा नमुष्मसेष्टये देवतीर्नः सधमाद इन्द्रे सन्तु विवाजाः कुर्वन्तो याभिर्मदेम आघत्वा वान्मनात्तस्तो दृग्धो धृष्णवियानः विणोरक्षन्न शक्योः आयत्रुवः सदक्रदपाकामम् जलिद्रेणा विणोरक्षन्न सचीभिः तस्मदिन्द्रः पोऽप्रदद्भिर्जिगायनानदद्भिः स्वास्त्रदद्भिर्धनानि हिरण्यरथम् तं धनावाञ्छनस्तनिकासनयेतनोदात् आश्विनामस्वावत्येषायातं समीरया गोर्धस्राहिरण्यवत् समानयो जनो हि वाम्रसोदस्रावमर्त्यः समुद्रे अस्तिने याते या अग्न्यस्य मूर्धनि चक्रम् रथस्य ये मधुः परित्यामन्यदीयते हस्तमुषःकथप्रिये भुजे मर्तो अमर्त्ये अन्नक्षसे विभावरि वयम् विदे अमन्मह्यारावराकारे अस्तेन चित्ते अर्षि वन्दे विरागहिवाजेभिर्दुहितर्तिवः अस्मे रयम् निधारय त्वमग्ने प्रथमो अङ्गीरार्षद्देवो देवानामभवः शिवस्तथा तव व्रते कवयो विद्मना वसोजायन्तमरुतो भ्राजादृष्टयः त्वमग्ने प्रथमो अङ्गीरस्तमः कविर्देवानाम् परिभूषसिं प्रदम् विभुर्विश्वस्मै भुवनाय मे धीरोऽत्विवादादयः प्रविधातिदाय मे त्वमग्ने प्रथमो मातरिश्वन आविर्भवशुक्रतूया विवस्वते हरे येताम् रोदतीहो द्रवोर्ये रत्नो भारमयजो महोवासो त्वमग्ने मनदे व्यामावासयः पुरोरवासे सुकृते सुकृत्तरः स्वात्रेण यच्चित्रार्मत्यसेवल्यात्मा पूर्वमनयन्नापरम् पुनः त्वमग्ने वृषभः पुष्टिवर्धनमुच्यतस्पृजे भवति श्रवाय्याः यावूतिम् परिवेदामषट्कृतिमेकायुरग्ने विष आविवासि त्वमग्ने वृजनवर्तनिम् नरम् शक्मन् विवर्षि विदधे विचर्षणे यः शूरसाता बलिदग्ने धनेन दभ्रेभिश्चित्समृताहम् त्रिभुजसः
कुन्तमग्ने अमृतत्तमुत्तमे मत्तम् दधासिस्तमसे दिवे दिवे तस्तादृशानमुभयाय जन्माने मयः कृणाढि प्रजा च सूरये वन्नो अग्ने धनये धनानाम् यशसम् कारम् कृणिस्तवानः यज्ञामकर्मावसानमेन देवैर्या वा पृथिवी प्रावसन्नः तन्नो अग्ने मित्रोरुपस्था देवो देवेष्वनवद्यजाग्रीभिः अनुकृद्बोधिप्रमादिष्टकारवे त्वम् कल्याणवसुविस्मोपीषे त्वमग्ने प्रमादिष्टम् पितासि नष्टम् वायस्पृक्तव नामयो भयम् तम् पारायः सदिनस्तम् सहस्रिणः सुवीरञ्जन्त्यव्रतपामदाभ्य वामग्ने प्रथममायुमायवे देवागन्धन्महोरस्य विस्पतिम् रामगन्धन्मनोरस्य दासनीम् पितुर्यत्पुत्रो मम कस्य जायते वन्नो अग्ने तव देव वायुभिर्मघो नो रक्षधन्वश्च वन्द्यान् राधादोकस्य तनये गवामस्य नीमेषम् रक्षमाणस्तमव्रते त्वमग्ने यज्ञवे वायुरङ्गारो निषङ्गाय चतुरक्षयुध्यते राधौन्याभृताय धायते गीरेऽस्मिन्मन्त्रम् मनसा मनोषितम् पुरुषंसाय माघते स्मार्णयत्रेऽग्नः परमम् मनोषितते आद्रश्च यत्समतिरुच्यते पिता प्रभागंसास्य प्रतिदा विरुष्टरः त्वमग्ने प्रयनदक्षिणम् नरम् वर्मेव स्योतम् परिभाति विस्मताः दक्षत्मायोगासदोऽस्यो न कृज्जीव जातम् विजते सोमपादिवः इमामग्ने सरणिम् मे मृगो न जिममध्वानम् यमकामदूरात् आभिः पिता प्रमादि सोम्यानाम् प्रवीरस्त्रिगन्मत्यानाम् वृष्णदग्ने अङ्गिरस्पदम् गिरोयादिवत्सदने पूर्ववच्छूचे अच्छायात्यावहारी व्यञ्जनमासादय बर्हिणि दक्षिणप्रियम् येतेनाग्ने ब्रह्मणा वावृधस्वशक्ती वायत्ते जग्रमाविदा वा उत्तरप्रणेष्वशिवस्यो अस्मान् सन्नस्मृतसुभक्त्या वागवत्या इन्द्रस्य न वीर्याणि प्रबोधञ्जानि जगार प्रथमानि भज्री अहन्न हिमन्वमस्तनर्दप्रभक्षणा अभिनत्पर्वदाना अहन्नहिम् पर्वते सृष्टिजानम् दृष्टा श्रीवज्रम् पर्यम् प्रदक्ष आस्राजीवधेन भस्यन्तमाना अन्तः समुद्रमवजग्मुरापाः धायमानो वृणीततो मन्त्रकर्तृकेष्वविव सुतस्य आदायकम् मघवाधत्तवज्रमहन्नेनम् रथमजामहीनाम् प्रतिविन्दाहन् रथमजामहीनामान् वायिनाममीनाः
गोतमायाः सूर्यम् जनयन्त्यामुषासम् तादीनासत्रम् रविला विविक्षे अहम् रत्नम् रत्नरम्यम् समिन्द्रो वज्रेण महामधेन गन्धाम् देवकुलीतेनाविरत्नाहिस्तयतरो वृक्पृथिव्याः धर्मदाहि जक्मे महावीरन्दो विभागमेधीशम् नागारीरस्तमृजिम्बधानाम् समृजानास्ति विषयिन्द्रसत्त्वः अपादहस्तो अमृतञ्जलिन्द्रमास्य वज्रमधिकारो जघाना प्रतिमानम् बुभोषन्मुरुत्रावृत्रासगत्यस्तः अगरन्नभिन्नमभुजासरानम् मनोरुहानादीयम् चापाः याश्चिद्रत्नोपाहिना पर्यतिष्ठत्ता सा महिर्वत्सु दस्येर्बभूव नीचावाया अभवद्रत्नपुत्रेन्द्रो अस्या अभवधत्यभार उत्तरासूरधरः पुत्रासीत्तानुस्तये बलवत्सानधेनुः अरिष्ठम् दीनामनिवेशनानाम् काष्ठानाम् मध्ये निहितम् शरीरम् वृत्तस्य निन्यम् विचारम् चापो दीर्घन्तमाशयदिन्द्रशत्रुः दासपत्नीलही गोपादिष्ठनिरुद्धावः पणिने भगवाः अपामिलमपि हितम् यदासीद्वृत्तम् च घन्ता अभवत्प्रभार अस्यो वारो अभवत्तरिन्द्रसृजे यत्त्वा प्रत्यहम् देवयेकाः अजयोगाजयस्सूरतो मम वासुयस्तत्तमे सप्तसिन्धूने तास्मै मृत्युन्नरम् यतुस्तीहे धनयाम् निगमकीरध्राजुनिञ्च इन्द्रस्तयज्जुयुधाते अहिष्टोतापरीभ्यो मघवा विजिज्ञे अरे ज्ञातारङ्गमावस्य इन्द्रहृदि यत्ते जग्धृशोभीरगच्छते नवजयन्नाभतिञ्जस्तवन्ति श्येनो न भीतो अजारो रजांसि इन्द्रो जातो वासितश्च राजासमस्य च शृङ्गिणो भद्रबाहुः राजाक्रयति जर्षणीनामनान्नने निष्फलिता बभूव भाग्यम् नो अपि वातयमनाः एकायामोपगव्यम् स इन्द्रमस्माकम् सुप्रमादिम् वा वृधाति नामृणत्पुविदादस्तया योगभाङ्गे सम्परमावर्जदेनः उपेरहम् धनदामुप्रतीदम् दृष्टाङ्गस्येनोपसतिम् वदामि इन्द्रम् नमस्तन्नोपमेभिरक्तैर्यस्तोत्रभ्यो हव्यो अस्यामन्ने विसर्वदेन युषधीन्द्रसत्तसमयोगाजयस्य भक्ति तोष्पूयमान इन्द्रभूरि वामम् वापनिर्भूरस्मदधिप्रवृद्धा प्रधीर्हिरस्यम् धनिनम् गणेनान्येकस्तरन् उपसागे धीरिन्द्र मनोरथे विषुणक्ते व्यायन्नयत्कालस्तनकाः प्रेमीयोः परागच्छेर्णा
यज्वानो यज्ञभिस्पर्धमानाः प्रयद्दिवो हरिमत्सादरघ्रणिरव्रताम् कथमो लोकस्योः अयो यत्सन्नपद्यस्य तेनामया स्वयं रक्षितयो नमस्वाः नवद्रयो निरष्टा प्रवद्भिरिन्द्राश्रितयम् गायन् प्रवेदान् ऋततो दक्षदश्चायो वोधयो रजस इन्द्रभारे अमानोऽधिवादस्य मुच्चाप्रदम् वदस्तु वदः संक्रमावः चक्रानाथः परेणहम् पृथिव्या हिरण्येन मलिना शुभ्रमाणाः नलिन्मानाथस्थितिरस्तयिन्द्रम् परिष्पदो अदधात् सूर्येण परियनिन्द्ररोदसी मुखे अभुभोजेर्महिना विश्वदस्सीम् अभिमन्यमानेन ब्रह्मवीरतमोदस्योमिन्द्र तदेकस्मिद्युत्या अन्तमापन्नमायाभिर्धनताम् पर्यभूवन् इयमभद्रम् मृडवश्चक्रयिन्द्रो निर्ज्योतिषातमशोकाधुक्षते अनस्वदामक्षरन्नापो अस्यावर्धतमध्यानाव्यानाम् धीनेन मनसादमिन्द्रवो यक्षेण हन्तानाहन्नभिद्यून् याविष्ठति लेभितस्य दृढा विसङ्गिनामभिनश्चष्टमिन्द्राः मघवन्याभतो यो वज्रेण शत्रुमवधीः प्रसन्नम् अभिषिद्मादियादस्य तत्त्वाभिरित्नेन वृषभेनापुरोभेत् संवज्रेणादृष्टमिन्द्रप्रस्वामधिवाजिरच्छाददानः आकृत्रमिन्द्रयस्मिन् जागम् रावो युध्यम् तम् वृषभन्त सत्यम् अभक्त्युदोरेणुर्नक्षदत्यामुच्छैर्तेजो निराख्यायुतस्थौ आवश्रमम् वृषभम् दुःख्या दुःखेत्रजेषे मघवाञ्छिर्गेमाम् योगिरत्रदस्तिवांसो अक्रन् शत्रु यदामधरामेदनागः विष्टिन्नो अत्याभवतम् न वेदता विभुर्भाग्याम उतरातिरस्मिना युवोरियन्द्रम् हिम्ये भवासगोऽभ्यायम् धेन्या भवतम् मनीषिभिः पवयो मधुवाहनेन देशोमस्य वेनामजविस्मयित्वीदुः सम्भारस्तभिजात आरभेत्तिर्नक्तम् यातस्त्रिर्वस्मिनादिवा वाणे अहन्त्रिरवस्य गोहनात्रिरस्य नित्यम् मधूना विवीक्षणम् निर्वाजापतीरिषो अस्मिना इमम् दोषा अस्मभ्यमुषदुष्टविन्मतम् निर्वर्तिर्यासन्दर्णवर्धेने त्रिसुप्राप्येत्तेदेव शिक्षतम् निर्मान्त्यम् भरतमस्मिना इमम् नृपृक्षो अस्मे अक्षरेव बिम्बतम् निर्मालयम् बहतमस्मिना इमम् निर्देवतात्रिहृदावदम् धियाः निःसौभगत्वम् निरुदस्रवाम् निरसृष्टम् भाम् दूरे दुहितारुभद्रथम् निर्मा अस्मिना दिव्यानि भेषजालि
विक्रोदत्तमध्यः ओमानम् संयार्मणाय सूनवे त्रिधातु सम्मावहतम् सुभस्पति ब्रह्मास्विनाय जता दिवे दिवे वरत्रिधातो पृथिवीमादायतम् सत्यारत्यावरावत आत्मे भवादस्वतराणि गच्छतम् त्रिरश्विना सिन्धुभिस्सप्तमातृभिस्तय आहावात्रेदाः विष्कृतम् तिस्रः पृथिवीरुपरिप्रपाधिवो नागम् रक्षेते द्विभिरस्तिभिर्हिताम् त्रयो बन्धुरो येतनीलाः कदायोगो वाजिनो रासभस्तेन यज्ञम् नासत्योपयातः आनासत्यागच्छतम् भूयते हविर्मध्वः पिबतम् मधुमेभिरासभिः शिवोर्हिवोर्वम् सवितोषतोरसमृताय चित्रम् धृतवन्तमिष्यति आनासत्यात्रिभिरेकादशीरिह देवेभिर्यागम् मधुमेजमस्तिना प्रायुस्तारिष्टम् नीरवाम् निर्गतम् वेदातम् वेदो भवतम् सदा भुवा आनो अश्विना प्रवृतारथेनात्माञ्चम् प्रजम्बहतम् सुवीरम् शृण्वन्ता वामवतेजो हवीमृभे च न भवतम् पायधातौ वयाम्यतिम्राधमम् स्वस्तये वयामित्रावरुणा विहामगे वयामिरात्रीम् निरगो निवेशनीम् वयामिदेवम् दविचारभूतये आकृष्णेन रजसा वर्तमानो निवेदयन् नवतम् मर्त्यम् च हिरण्येन च विचारधेन देवो यानि भुवनानि पश्यन् यादिदेवः प्रवतायात्युत्पदायाति शुद्धाभ्याम् यजतो हरिभ्याम् आदेवो याति सविता परावतो भविष्यादुरिता बाधमानः अभिवृतम् वृषणेर्विश्वरूपम् हिरण्यहम् यजतो बृहन्तम् आस्थाक्रसम् कविता चित्रभानः कृष्णारदाम् शिरवीषीम् प्रधानः विजयाच्छावास्ति निपातो अक्षन्व्रतम् हिरण्यप्रमुखम् वहन्तः तस्वत्पितस्य पितुर्देव्यस्योपस्थे विस्ता भुवनानि तस्वः विश्वाद्यावस्य विदुर्वा उपस्थान्येकायवस्य भुवने विराठात् आनिन्दरस्य ममृताधीतस्तु निहप्रावीतुलमुखश्चितेतत् ऋतुवर्मा अन्तरिक्षान्यत्यगभीरमे भासुरस्वनीतः पृथिव्या श्रीधन्वयोजना सप्तसिन्धून् हिरण्याक्षस्य पिता देवागात्रधत्नादासु देवार्याणि हिरण्यमानस्य पिता विचर्षणि रुभे वा पृथिवी अन्तरीयते अपामी भाम् बाधा देवे सूर्यमभिकृष्णे
रजसात्यावृणोति हिरण्यहस्तोऽसुरस्तु नीधस्तु प्रलीनस्तु मान्यात्पर्वाण्य अपसेधम् रक्षतो यासुधानस्तादेवम् राजिदोषम् प्रीणानः ये देवन्धा सविदः पूर्व्यादो रेणवस्तु कृता अन्तरिक्षे ये ब्रह्मा अद्यपतिभिः सुखेभिर्का च नो अधिनब्रूहिदेव यत्त्वम् पुरोणाम् ईशाम् देवयतीनाम् अग्निम् सूक्तेभिर्मजोभिरीमहेयम् जीवितन्यैरगे यथासो अग्निम् दधिरे दोवृतम् प्रविष्टम् तो विधेमते तत्त्वम् न अद्य सुमना जिहाविता भवाजेषु सन्ध्या तन्मादूतम् व्रीणीमहे होदारम् विश्ववेदसम् अहस्ते सतो विचारम् चर्चयो दिविस्त्रे सन्ति भागवाः एकादस्तावरो नो विश्वो अन्यमासम् धूतम् भद्रमिन्धरे तेषाम्मे जयवित्तजाधनम् यस्ते ददा समस्याः मन्त्रोदाभिरवाधिरत्ने धूतो विशामाधि देविष्टासङ्गाय प्रसाद्रुवादानि देवासन्मुदा दैरत्ने सुभगे कवित्तमाहूयते हरिः तत्परमा अद्य सुमना उता परम् दक्षि देवान् सुवीर्या सन्धे मित्तारमस्मिनमुपस्वराजमासते गोत्राभिरज्ञम् मनोरस्तमिन्धरे शर्माम् स्वादिस्पृधाः धनन्तो वृत्रमातरम् रोदसी अपपुरुक्षयाय दक्षिणे भुवर्तन्ते वृढाद्युम्नाहो नष्टम् ददस्तोकवृक्षिणो हंसीनस्त्वमहासिसोजस्वदेव वीतमः विधोमग्ने अरुणम् वीजेद्यसिलप्रदत्तदर्शनम् देवा सोमनवे सदुरियनिष्टम् नव्यवाहन कङ्कन् भोमेध्यादिशर्धरस्पृशङ्गम् मृगायमोपस्तुतः समाग्निम् मेध्यादितिष्ठन्वाजीधरतादधि परचक्रेणोदीनियुक्तमिमादिजस्तमग्निम् वर्धयामसि राजस्वोर्धिष्वधामोऽस्तीते देवेष्वाप्यम् कौमारस्य श्रुत्यस्य राजसितनामृणमहारासि ऊर्ध्वभूषणभूतये तिष्ठा देवो न कविता ूर्ध्वोजस्तनीकायजन्यभिर्भागद्भिर्विक्मयामहे ऊर्ध्वो नः पाच्यम् न धोनिकेतुना विश्वम् नमकृणन्तः ऊर्ध्वान् चरधाय जीवसे विदा देवेषु नोदुवाः पाहिनो रक्षसः पाहि धूर्तेन नाम्नः पाहीषमुतभाजिघाम् ततो बृहद्भातो जमिष्य धने भविष्यत्तिजनाम् हस्तबद्धम् भरो अस्मद्भृगन् सोमत्यस्तीते अत्यक्तभिर्मानस्तविपुरीशः अग्निर्वौमे सुवीर्यमग्निः कन्वाय सौभगम्
कामन् वित्रोदमेध्यादिभिमग्निस्तादावोपस्फुतम् अग्निना सर्वसंयतम् परामतमुक्तादेवम् भवामहे अग्न्यन्नयन्नवभास्तम् बृहद्रथम् दुर्गीतम् तस्य भेदः नित्यामग्नेमनुद्धेयोर्यजनायुधस्वते ईशेषकन्दाऋतजातमुक्षितो यन्नमस्यन्ति दृष्टयाः एषासो अग्नेरमामन्तो अर्चयो भीमासो नः प्रतीकये अक्षस्विहस्तसमित्यातुमावतो विश्वम् तमत्रिणम् दः एनम् वස්සद्धो मारुतमनर्वाणम् रथे शुभम् अभिप्रदायता देवृष्टिभिः स्वागम् वासीभिरञ्जिभिः ध्यायन्तस्वभानवः येन धृङ्गयेषाङ्गदाहस्तेषु यामन् चित्तमृञ्जते नमःश्रद्धाय कृष्णाये एतद्युम्नाय कृष्णे देवत्तम् ब्रह्मगायता तम् भागो श्रद्धम् प्रेरम् यच्छद्धो मारुतम् ब्रह्मेण सस्तमावृधे ओमर्गच्छानो दिवस्तत्पश्च धूतयः यत्सेमन्तम् दधोनुता दिवोजामायमानोषो दध्रपुत्राय मन्यवे दिवीरवर्णो दिविः एषामग्नेषु पृथिवीषु जन्माङ्गीव विश्वतीः धियायामेषु रेजते स्थिरम् धियायामेषाम् मयो मातुर्निरेतवे यत्सेमनुद्धितासवाः नृत्यसो न भोगिरः काष्ठाग्नेष्वत्मना भास्राभिज्ञातवे किञ्चिद्धादीर्घम् मृदम् विहोनपादमृद्धम् तस्या वयम् जियामाभिः मरुतो यद्धमो फलम् जनाङ्गजुच्चवीतरा गिरीन्द्रजुच्चवीतरा तद्धयाङ्गी मरुतस्तम् अभ्रभते धन्ना शृणोति कस्तीनेषाम् अजानदीभमातृभिस्तन्दिगन्धेषु भोजुवाः तत्रोषु मादयाध्यै अस्त्रिष्मामदाय भस्मजष्माभजमेषाम् विश्वम् जीवसे प्रियः पिता पुत्रम् न हस्तयोः वृत्तपरीणः मनोनम् तद्वो अर्थम् गन्तादिवो न कृसिद्ध्याः भोगावो नरन्यन्ति वस्तुम्नामज्ञाम् समरुदक्ष्मासुमिता तद्योऽयम् वृष्टिमातरो मत्ताः सस्यादाना को रामो अमृतस्यात् भावो मृगो गयवसेयविका भूतजोष्यः तथा यमस्य दानुवा मूर्णः परापरा निर्वेजर्भणावसीत् कृष्णाया सह सत्यम् तेषामवन्तो धन्वन् जिलारुद्धिया सह यम्
वन्द्यमाता आस्येव विद्युन्वीवादिमत्सन्नमाता श्रीभक्ति श्रेयाम् वृष्टिरसज्ञि शिवादित्तमः कृण्वन्ति वज्रन्येनोदभागेन पृथिवीम् युञ्जन्ति अधस्तनान् मरुताम् विष्टमासत्तमार्तीवम् हरेयन्तः प्रमाणूढाः मधुतो वेणुपाणिभिः चित्तारोदस्तदीरनो यादेव कीर्तयामभिः विरामस्तम् मे मयोरथा अस्मासेषाम् संस्कृताभीषवः अच्छावदातनाम् विराजराजे ब्रह्मणस्पतिम् अग्निम् मित्रम् नरदृशाम् नीहिस्वागमास्ते पर्जन्यनिवदनः गायत्रमुख्यम् अन्तस्तमारोदम् घनम् वेदम् परस्मृतियम् अस्मे वृद्धारण्या అమ్మ దయ ఉంటే అన్నీ ఉన్నట్టే. శ్రీ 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 లలితా త్రిపుర సుందరి పీఠం సింహాచలం.